माघारूपिणी देववल्लवी निर्भच्छन्दरूपिणी महादेवताम् शुभं मन्त्रं मार्गान्धसमं देवतां सम् आधरभजने देवी मन्त्रां शुभं देवदायिनी शुभाद्यं मन्त्रबाहुल्यं सर्वदेवतां दुर्गाज्ञावल्लवी शुभं प्रदं वेदप्रदायिनी सर्वमङ्गले रूपिणी देवलङ्काररूपिणी देवतां सर्वमङ्गलायं शुभं मन्त्रायं वेदालङ्गप्रदर्शनं शुभं देवताम् एकवल्लवी कृपालङ्गिनी माधवरनागिनी एकप्रभत्यो सुन्दर प्रकस्पति सान्दरूपिणी धर्मलङ्गप्रभागिनी शुभं मङ्गलरूपम् आदिशङ्कर परमरूपं देवताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते भावप्रभजं शुभं मन्त्रं शुभलक्ष्मी योगी ममतावम् मवद्यां शुभाद्यारूपं महादेवम् उपस्थां शुभं मन्त्रम् ॐ व्रतं स्वालारवदं शम्भूतवदं सर्ववदं कृपावदप्रदाय वदवदप्रदा सन्दराशब्दरबुधेः एह प्रपद्योपादन ब्रह्मवासम् शुद्राधनं शुभं मङ्गलं सर्वेश्वरे मादलङ्गिनी महादेवदागिनी देववल्लभरूपं सुभागम्यप्रदासनम् उवासं सर्वदेवी मादन्